अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी इत्येतस्य ब्रुनई यात्रायाः द्वितीयं दिनमद्य सुल्तान हाजी हसन बोल्किया इत्यनेन समं कुर्यात् प्रतिनिधिमण्डलस्तरीयां वार्ताम्। अनेकेषु महत्त्वपूर्णेषु सन्धिपत्रेषु भवेत् हस्ताक्षरम्। अद्य ब्रुनई देशतः सिंगापुर देशं प्रति प्रस्थितः स्यात् प्रधानमन्त्री नरेन्द्र मोदी। स्वीयं समकक्षं लॉरिस वोंग इत्यमुना समं कुर्यात् विपक्षीयां मन्त्रणाम्। व्यापार निवेश क्षेत्रयोः नवसम्भावनानाम् उद्घटितानि स्युः द्वाराणि। रक्षामन्त्रिणः अध्यक्षतायां सेनात्रयस्य प्रथमं संयुक्त सेना निदेशक सम्मेलनम् अद्य। सशक्त और सुरक्षित भारत इति विषये सर्वैः सैन्य निदेशकैः समं सुरक्षा प्रकरणेषु समाचरिता स्यात् महत्त्वपूर्णा चर्चा। त्रिपुरा राज्यस्य उग्रवादी समूहद्वयेन समं शान्ति सन्धिपत्रेषु अद्य भवेत् हस्ताक्षरम्। केन्द्रीय गृहमन्त्री अमित शाहः अथ मुख्यमन्त्री माणिक साहा उपस्थास्यतः। हरियाणा निर्वाचनार्थम् अद्य भाजपा कांग्रेस इति दलद्वयमपि प्रकाशयेत् प्रथमां सूचीं। तत्रैव जम्मू कश्मीर विधानसभा निर्वाचनम् उद्दिश्य सकलानि अपि दलानि सन्ति प्रचाराभियाने संलग्नानि। तावत् राहुल गान्धी अद्य रामबन अनन्तनाग जनपदयोः निर्वाचन प्रचाराभियानस्य कुर्यात् समारम्भम्। विदेशवार्तायां रूस देशेन समं संघर्षमध्ये यूक्रेन देशे गतरात्रौ चतुर्णां मन्त्रिणां पदत्यागसूचना। ज़ेलेन्स्की प्रशासने सम्भावित परिवर्तनात् प्राक् ऊहापोह स्थितिः। क्रीडावार्तायां पेरिस पैरालम्पिक प्रतियोगितायां साम्प्रतं यावत् भारतेन प्राप्तानि 20 पदकानि। अजित सिंह शरद कुमार इति क्रीडकद्वयेन रजत पदकं तावत् प्राप्तं। तावत् मरियप्पन इत्येषः प्राप्तवान् कांस्य पदकम्। अद्य तावत् साइक्लिंग, पावर लिफ्टिंग, एथलेटिक्स, शूटिंग, तीरंदाजी इत्येतेषु खेलेषु पदकप्राप्तेः आशा। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी ब्रुनई सिंगापुरयोः यात्राम् उद्दिश्य गतः अस्ति। निजयात्रायाः प्रथमे चरणे प्रधानमन्त्री मोदी ब्रुनई इत्यत्र प्राप्तः। अद्य तावत् प्रधानमन्त्री नरेन्द्र मोदी ब्रुनई देशस्य सुल्तान पदासीनेन समं प्रतिनिधिमण्डलस्तरीयां वार्तां समाचरेत्। अत्रान्तरे द्वयोः देशयोः मध्ये सन्धिज्ञापनपत्रेषु हस्ताक्षरं भवेत्। सममेव प्रधानमन्त्री नरेन्द्र मोदी ब्रुनई देशस्य सुल्तान पदासीनस्य हसनल बोल्किया इत्येतस्य परिजनान् अपि मेलिष्यति। एतदनन्तरं प्रधानमन्त्री अद्य मध्याह्ने ब्रुनईतः सिंगापुर देशं प्रति प्रस्थितः स्यात्। तत्र सिंगापुर यात्रावधौ प्रधानमन्त्री नरेन्द्र मोदी सिंगापुर देशस्य प्रधानमन्त्रिणं लॉरेंस वोंग इत्यमुं मेलिष्यति। सहैव सः सिंगापुरे निवसतः भारतीय समुदायमपि मेलिष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या त्रिदिनात्मिकीं यात्राम् उद्दिश्य महाराष्ट्रं गता अस्ति। तावत् अद्य राष्ट्रपतिः लातूर स्थलम् उपेत्य उद्गीर बुद्ध विहारस्य उद्घाटनं कुर्यात्। ततः अनन्तरं राष्ट्रपतिवर्या महाराष्ट्र प्रशासनस्य शासन अपल्यादारी इत्येतस्याः अथ मुख्यमंत्री माझी लड़की बहिन योजनायाः लाभार्थिनाम् एकां सभां सम्बोधयेत्। तत्रैव राष्ट्रपतिपदासीना द्रौपदी मुर्मुः नान्देड स्थलस्य तखत सचखंड श्री हजूर साहिब इत्येतस्य दर्शनार्थमपि प्रस्थिता स्यात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः महाराष्ट्रस्य यात्रावधौ पुणे इत्यत्र सिम्बायोसिस् अन्ताराष्ट्रिय विश्वविद्यालयस्य 21 दीक्षान्त समारोहे सम्मिलिता अभवत्। अत्रावसरे राष्ट्रपतिः अकथयत् यत् नारीशक्तेः विकासः देशाय गर्वविषयः भवति। राष्ट्रपतिः छात्रान् प्रति आह्वानम् अकरोत् यत् ते एतादृशानां तन्त्रांशानां प्रविधीनां च विकासं कुर्युः यैः समाजस्य वंचितवर्गः लाभान्वितः भवेत्। आज मुझे ये देखकर बहुत खुशी हो रही है
कि स्वर्ण पदक पाने वाले 11 विद्यार्थियों में से 8 छात्राएं हैं। इनमें से 2 बेटियां हमारे पड़ोसी देश नेपाल से भी है। मैं सभी बेटियों को हार्दिक बधाई देती हूँ। आज हमारे बहनें और बेटियां हर क्षेत्रों में आगे बढ़ रही है। नारी शक्ति का विकास देशवासियों के लिए गर्व की बात है। ये देश के विकास का एक महत्वपूर्ण मापदंड भी है। मैं चाहती हूँ कि आप लोग देश के विभिन्न समुदायों और क्षेत्र की संस्कृति और उनकी आज की ज़रूरतों को समझें। इस जानकारी के आधार पर आप ऐसे सॉफ्टवेयर, हेल्थ केयर प्रोडक्ट और मार्केटिंग स्ट्रेटेजीज बनाएं जो सबके, विशेषकर वंचित वर्गों के लोगों के विकास में सहायक हो। राष्ट्रपति पदासीना द्रौपदी मुर्मु मुंबई महानगरे चैत्यभूम्यां बाबासाहेब भीमराव अम्बेडकर वर्याय श्रद्धाञ्जलिम् अर्पितवती। बाबासाहेब वर्यं नमस्कृत्य असौ उक्तवती यत् भारतीय संविधानस्य निर्मातुः बाबासाहेब वर्यस्य मूल्यानि आदर्शाः च अस्माकं राष्ट्रस्य सततं मार्गदर्शनं कुर्युः। तावत् महाराष्ट्र यात्रायाः द्वितीये दिने राष्ट्रपति पदासीना द्रौपदी मुर्मु महाराष्ट्र विधान परिषदः 100-वर्षपूर्ति समारोहं समबोधयत्। राष्ट्रपतिः अवदत् यत् महाराष्ट्र विधान परिषदा महाराष्ट्रस्य लोकेभ्यः आशानाम् आकाङ्क्षाणां च अभिव्यक्तिः प्रदत्ता अस्ति। सा परिषदः सर्वेषामपि वर्तमानसदस्यानां पूर्वसदस्यानां च योगदानं तत्र प्रशस्तवती। राष्ट्रपतिः तत्र अकथयत् यत् महाराष्ट्र विधान परिषदा वादसंवादयोः स्वस्थपरम्परा स्थापिता, येन लोकतान्त्रिकमूल्यानां दृढीकरणं जातम्। रक्षामन्त्री राजनाथ सिंह अद्य लखनऊ यात्रायां भवेत्। रक्षामन्त्री तत्र लखनऊ नगरे सेंट्रल कमाण्ड इत्येतस्य मुख्यालये आयोजयिष्यमाणे प्रथम संयुक्त सेना निदेशकानां सम्मेलने भागं गृह्णीयात्। केन्द्रीय गृह सहकारिता मन्त्रिणः अमित शाहस्य उपस्थितौ अद्य भारत प्रशासनस्य त्रिपुरा प्रशासनस्य नेशनल लिबरेशन फ्रंट ऑफ त्रिपुरा NLFT इत्येतस्य अथ ऑल त्रिपुरा टाइगर फोर्स ATTF इत्यस्य च प्रतिनिधिभिः समम् एकस्मिन् सहमतिज्ञापने हस्ताक्षरं करिष्यते। अवधेयं यत् त्रिपुरा राज्यस्य मूलनिवासिनां समस्यानां स्थायि समाधानाय केन्द्रीय गृहमन्त्रिणः अमित शाहस्य उपस्थितौ एतस्मिन् वर्षे मार्च मासावधौ त्रिपुरा केन्द्रप्रशासनानां मध्ये एकस्मिन् त्रिपक्षीय सहमतिज्ञापने हस्ताक्षरं कृतम् आसीत्। प्रशासनं चिन्तयति यत् इत्थं क्षेत्रे हिंसा संघर्षविरामः च विरम्यते, शान्तिस्थापने साहाय्यं च प्राप्स्यते। जम्मूकश्मीर विधानसभायाः निर्वाचनस्य प्रथमचरणाय प्रचारः तीव्रः सञ्जातः। एतस्मिन् चरणे सेप्टेम्बर् मासस्य 18 दिनाङ्के मतदानम् अनुष्ठास्यते। अत्रान्तरे तावत् कांग्रेस दलस्य नेता राहुल गान्धिः अद्य रामबन अनन्तनाग जनपदयोः स्वदलपक्षे समर्थनम् अभियाचितुं निर्वाचनप्रचाराभियानस्य समारम्भं कुर्यात्। सकलानि अपि दलानि अत्र प्रचारे अत्रान्तरे सन्ति संलग्नानि। हरियाणा राज्ये अनुक्रमं तृतीयवारं प्रशासन निर्माणे प्रयासरतं भाजपादलं प्रत्याशिनां नाम्नां विषये विमर्शम् अपूरयत्। अत्रत्य 90 विधानसभासनेभ्यः नामाङ्कनं श्वः प्रभृति आरभ्यते। संभावना अस्ति यत् भाजपादलं कांग्रेसदलम् अन्यदलानि च स्वीयप्रत्याशिनां नाम्नां प्रथमसूचीं ख्यापयितुं शक्नुवन्ति। केन्द्रीय मन्त्रिणः अथ हरियाणा प्रदेशस्य निर्वाचन प्रभारिणः धर्मेन्द्र प्रशासनस्य गृहे हरियाणा राज्यस्य भाजपा नेतॄणां महत्वपूर्णोपवेशनं समायोजितम् आसीत्। पश्चिम बंगाल सांस्कृतिक साहित्यिक मंचः अथ पश्चिम बंगाल विधानसभायां विपक्षस्य च नेता सुवेन्दुः अधिकारी आर्जीकर चिकित्सकीय महाविद्यालये जातायाः घटनायाः विरोधे प्रदर्शनं कुरुतः। अत्रावसरे भाजपा नेता सुवेन्दुः अधिकारी उक्तवान् यत् 5,000-अधिकाः महिलाः विरोधं कुर्वत्यः सन्ति। भाजपादलम् एतासां समर्थने अस्ति। ममता बैनर्जी इत्येषा स्वपदं त्यजेत् इति अपेक्षां कृतवान् सुवेन्दुः अधिकारी। पश्चिम बंगाल राज्ये ममता प्रशासनद्वारा विधानसभायाम् उपस्थापिते महिला सुरक्षा संबद्ध विधेयके भाजपादलेन पृच्छा कृता।
भाजपा प्रवक्ता सुधांशुः त्रिवेदी उक्तवान् यत् केन्द्रे मोदी प्रशासनेन महिलाभिः सह हिंसाचरणक्रमं विरुध्य कठोरविधिः निर्मितः। असौ उक्तवान् यत् विगतेषु 3 वर्षेषु भाजपादलस्य महिला कार्यकर्तृभिः सह याः घटनाः घटिताः ताः आलक्ष्य ममता प्रशासनेन किं कृतमिति। छत्तीसगढ़ राज्यस्य दंतेवाड़ा बीजापुर स्थलयोः सीमावर्ती क्षेत्रे सुरक्षाबलानां नक्सलवादिभिः समं संघर्षः दुरपादितं गतः। अत्रान्तरे सैनिकैः 9 नक्सलवादिनः व्यापादिताः। दुर्घटनास्थलात् शस्त्रास्त्राणि विस्फोटकादीनि च प्राप्तं गतानि। ज्ञानवापी परिसरे भारतीय पुरातत्व सर्वेक्षणस्य अतिरिक्त सर्वेक्षणाय प्रस्तुत याचिकायां वाराणसी जनपद न्यायालये अद्य वादश्रवणं भवेत्। गतवादश्रवणे अंजुमन इत्यस्य अधिवक्त्रा उक्तमासीत् यत् पूर्वमेव भारतीय पुरातत्व सर्वेक्षणस्य वृत्तं ख्यापितं गतम् आसीत्। अधुना अतिरिक्त सर्वेक्षणस्य आवश्यकता नास्तीति। अवधेयम् इदं यत् गतवादश्रवणावधौ समाचरितं कार्याचरणं नैव पूरितमासीत्, अतः न्यायालयेन अग्रिमवादश्रवणाय सेप्टेम्बर् मासस्य 4 दिनाङ्कं सुनिश्चितम् आसीत्। जम्मूकश्मीर क्षेत्रं हि सकलं स्वसौन्दर्यार्थं विश्वप्रसिद्धमेव। अत्रत्यानि पर्यटनस्थानानि विश्वप्रसिद्धिं हि एतां द्विगुणितां कुर्वन्ति। जम्मूकश्मीरस्य गुलमार्गे तावत् पर्यटकानाम् आकर्षणस्य नूतनं केन्द्रम् एकं समुद्घाटितमस्ति। लेफ्टिनेण्ट् जनरल् इत्युपाधिभूषितेन MV सुचीन्द्र कुमार इत्येतेन गुले सेम् इत्याख्यस्य गुलमर्ग सेना संग्रहालयस्य उद्घाटनं विहितम् आसीत्। कश्मीरोपत्यकायाः सुरक्षां विकासं च वर्धयितुं भारतीयसेनायाः भूमिकया सह कश्मीरस्य समृद्धम् इतिहासं रिक्थसमृद्धिं च प्रकाशयितुं संग्रहालयः एषः विशिष्टः एव कश्चन उपक्रमः अस्ति। गुजरात राज्ये अतिवृष्टिः प्रवर्तमाना अस्ति। वृष्टिकारणेन अनेकेषु क्षेत्रेषु जलपूरस्थितिः अस्ति। एतदवलम्ब्य ऋतुविभागेन कच्छ, बनासकांठा, पाटन, मेहसाणा, सूरत इत्यादृशेषु स्थानेषु अत्यधिकवृष्टेः पीतवर्णीया सञ्चेतना प्रकाशिता अस्ति। ध्यातव्यमेव यत् गुजरात राज्यस्य अनेकेषु जनपदेषु वृष्टेः प्रकोपः अनुभूयमानः अस्ति। वृष्टिकारणेन च दुःस्थितिः अस्ति। तत्र लोकाः च समस्याः सम्मुखीकुर्वन्तः सन्ति। आन्ध्रप्रदेशस्य अपि अनेक क्षेत्रेषु जलप्लवस्थितिः जाता अस्ति। विजयवाड़ा जनपदस्य अनेकेषु क्षेत्रेषु अतिवृष्ट्या जलपूरः अवलोकितं गतः। प्रशासनद्वारा तत्र साहाय्योद्धारकार्यं सजवं प्रवर्तमानमस्ति। जनाः एतस्यां स्थितौ समस्याः सम्मुखीकुर्वन्ति। विजयवाड़ा जनपदे जलप्लवप्रभावितेषु क्षेत्रेषु NDRF दलानि सेवारतानि सन्ति। ड्रोन इति नभोयन्त्रेण अथ उदग्रयानेन दुग्धं, पेयजलम्, अन्यानि च खाद्यान्नानि प्रभावितक्षेत्रेषु सततं प्रेष्यन्ते। क्रीडावार्तायां पेरिस् पैरालम्पिक् प्रतियोगितायां साम्प्रतं यावत् भारतेन 20 पदकानि प्राप्तानि सन्ति। तावत् अजित सिंह, शरद कुमार इति क्रीडकद्वयेन रजतपदकम् अवाप्तम्। मरियप्पन् इत्येषः कांस्यपदकं प्राप्तवान्। अद्य तावत् साइक्लिंग, पावर लिफ्टिंग, एथलेटिक्स, शूटिंग, तीरंदाजी इत्येतेषु खेलेषु पदकप्राप्तेः आशा अस्ति। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।